छोड़ के भाग रही है, हम छोड़ के भाग रहे हैं, कब से कॉल कर रही हूँ, पीछे आती है तमेव चात्रयन् नित्यं भक्त्या पूर्णमव्ययम् ध्यायन्तु वन्दनस्यं च यजमानस्तमेव च अनादिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिको भवेत् ब्रह्मण्यं सर्वधर्मैक्यं लोकानां कीर्तिवर्धनम् लोकनाथं मदद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरज्येन्नरस्तदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो देवस्य यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयन्ति पुनरेव युगक्षये तस्य लोकविख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतले ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दानुष्टुप्तथा देवो भगवान् देवकीसुतः त्रिसामानुरयस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदृश्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्ति